नमस्कारं प्रार्थनापूर्वक नमस्कारं करोमि। तत्सर्वं अर्पणमस्तु। एकेवढ्यावरून पाणी फिरवा। ओम प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, ब्रह्मणे स्वाहा। मुखवासादे भोगी ताम्बूलं नैवेद्यार्थ नैवेद्यम खजुरा खाद्य नैवेद्यम समर्पयामि। तत्स ब्रह्मार्पणमस्तु। एक पळीभर पाण्यात सोडा। तत्स ब्रह्मार्पणमस्तु। नैवेद्यार्थ नैवेद्यम गोड खाद्य नैवेद्यम समर्पयामि। या एका पादुकाचा एक अभिषेक करायचा ना। पादुकाची पुढे घ्या तुम्हाला। 12 मिनिटं झालं. पाणी घ्या। चमचे घ्या तरी चालतं। हां, भरून घेतो। शुद्धोदक स्नानार्थे स्नान समर्पयामि। शुद्धोदक स्नानार्थे स्नान, शुद्धोदक स्नानार्थे स्नान समर्पयामि। शुद्धोदक स्नानार्थे स्नान समर्पयामि। घ्या घ्या, पाणी घ्या। शुद्धोदक स्नानार्थे स्नान समर्पयामि। शुद्धोदक स्नानार्थे स्नान, शुद्धोदक स्नानार्थे स्नान, शुद्धोदक स्नानार्थे, शुद्धोदक स्नानार्थे स्नान समर्पयामि। हरि ओम। स शीर्षा पुरुषा स औषधो व्रता स औषधो व्रता अवताभितं पुरुषतं एवं न्यायवन्द सर्वान् अद्वितीयजो बहुन्त्याहुतविदं यदोहिताः युधावणस्य महिमादो जायन्ते पुरुषापदो विश्वपुताणा त्रिपादस्य विपदव्यवेदं पदो ततो वेदं तनैमात् अभिषिक्ताः सप्तवेदं राजो वादो पुरुषाः स जातो वेदं पुरुषाः युवा यद्विदन्तो आविदवायुपुरुषं निर्मयं साध्या विश्वविदं तस्मादिवृत्तं तस्मादिवृत्तं तस्मादि समाहितं छन्दानां सुवितं स्मरणं स्मरणं छन्दो बलं बाहुन्यविधर्मः अवाशावयाः पुरुषाः अवरपादामुच्यते ब्राह्मणस्य मुखवासादिकं भावो राजकृतः ब्राह्मणः क्षुद्रो अजयतः चन्द्रमः मनसौ जातवीतं सूर्यः अजायतः मुखावृतं निर्पणनाभाः अस्मादिपीठनमिन्दपुरुषोः द्वैताः लोकस्मितं तस्मादिपीठं कृतः देवायनवीतं पुरुषोत्तम कुसुमः कुसुम यज्ञेन देवास्थानि कर्माणि प्रथमनाथे नायकं सचपुवे साध्याः सन्ति देवाः इति श्रीपुरुषोत्तम स शिक्षा स विशुद्धव्रतः स भूमिशुद्धव्रतः पुरुषं एवं ध्याते सर्वा सर्वाविभूते भव्यं सर्ववितैतावणस्य महिमातो जायन् पादो पदो विश्वविश्वविदभूतानां त्रिपादस्य त्रिपादस्य पुरुषाः यदो तस्मादिपुरुषाः पुरुषं पुरुषं देवं देवा देवाः यज्ञसन्तोः अस्य तस्मादिवेदम् आहारावृतस्य ब्राह्मणस्य मुखमासेन्द्रितं कृतः ओम शांति शांति। पंचभूता पयादि पंचामृत स्नान समर्पयामि, दधि स्नान समर्पयामि, शर्करा स्नानार्थे स्नान समर्पयामि, मधु स्नान समर्पयामि, मधु स्नान समर्पयामि, शर्करा स्नानार्थे स्नान समर्पयामि, दुग्ध स्नान समर्पयामि, दुग्ध स्नान समर्पयामि, शर्करा स्नानार्थे स्नान समर्पयामि, मधु स्नान समर्पयामि, दुग्धं स्नान समर्पयामि, दुग्धं स्नान समर्पयामि, शर्करा स्नानार्थे परत पाणी घालायचं पाच वेळा। शुद्धोदक स्नानार्थे स्नान शुद्धोदक स्नानार्थे स्नान समर्पयामि, शुद्धोदक स्नानार्थे स्नान, शुद्धोदक स्नानार्थे स्नान समर्पयामि, शुद्धोदक स्नानार्थे स्नान समर्पयामि। स्वच्छ धुवून घ्या। शुद्धोदक स्नानार्थे स्नानं समर्पयामि, शुद्धोदक स्नानार्थे स्नानं समर्पयामि, अभिषेक स्नानं समर्पयामि, शुद्धोदक स्नानार्थे स्नानं, शुद्धोदक स्नानार्थे स्नानं समर्पयामि, शुद्धोदक स्नानार्थे स्नानं, शुद्धोदक स्नानार्थे स्नानं समर्पयामि, शुद्धोदक स्नानार्थे स्नानं समर्पयामि, शुद्धोदक स्नानार्थे स्नानं। स्वच्छ धुवून घ्या। शुद्धोदक स्नानार्थे स्नानं समर्पयामि, शुद्धोदक स्नानार्थे परत गुरुदेव महेश्वरा हो, आता इकडे परत. गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। ब्रह्मानंदं परमसत्यं केवलं ज्ञानमूर्तिं परत एक ठेवा. तत्त्वमस्यादृश्यं काय हां ते तिथं वर ठेवायचं, आपण पुसून घ्यायचं स्वच्छ. पातेलं घेऊन जाऊ. पुसायला द्यायचं ना. हां ते. स्वच्छ पुसून घ्या। ब्रह्मानन्दं परमसुखं केवलं ज्ञानमोचनं द्वन्द्वातीतं।